हरये नमः। श्रीशुक उवाच गोप्यः कृष्णे वनं व्याते तमनुद्रुतचेतसः कृष्णलीलाः प्रगायन्त्यो निन्युर्दुःखेन वासरान् गोप्य ऊचुः वामबाहुकृत वामकपोलो वल्गितभ्रुरधरार्पितवेणुम् कोमलाङ्गुलिभिराश्रितमार्गं गोप्य ईरयति यत्र मुकुन्दः। यह इसी प्रकार के छंद से निबद्ध है, इसलिए इसको इस तरह ही गाना चाहिए। व्योमयानवनिता सह सिद्धैर्विस्मितास्तदुपधार्य सलज्जाः काममार्गण समर्पित चित्ता कश्मलं ययुरपस्मृतनीव्यः हन्त चित्रमबला शृणुतेदं हारहास उरसि स्थिरविद्युत् नन्दसूनुरयमार्तजनानां नर्मदो यर्हि पूजितवेणुः वृन्दशो व्रजवृषामृगगावो वेणुवाद्यहृतचेतस आरात् दन्तदष्टकवलाधृतकर्णा निद्रिता निखिल निद्रिता लिखितचित्रमिवासन् बर्हिणस्तबकधातुपलाशैर्बद्धमल्लपरिबर्हविडम्बः कर्हिचित् सबल आलिसगोपैर्गास्समाह्वयति यत्र मुकुन्दः तर्हि भग्नगतयः सरितो वै तत्पदाम्बुजरयो निलनीतम् स्पृहयतीर्वयमिवा बहुपुण्याः प्रेम वेपितभुजास्तिमितापः अनुचरैः समनुवर्णितवीर्या आदिपूरुष इवाचलभूतिः वनचरो गिरितटेषु चरन्तीर्वेणुनाह्वयति गास्सयदा हि वनलतास्तरव आत्मनि विष्णुं व्यञ्जयन्त्य इव पुष्पफलाढ्याः प्रणतभारविटपा मधुधारा प्रेम हृष्टतनवः ससृजुस्मा दर्शनीयतिलको वनमाला दिव्यगन्धतुलसी मधुमत्तैः अलिकुलैरलघुगीतमभीष्टमाद्रियन्यर्हि सन्धितवेणुः सरसि सारसहंसविहङ्गाश्चारुगीतहृतचेतस एत्य हरिमुपासत ते यतचित्ता हन्तमीलितदृशो धृतमौनाः सह बलस्त्रगवतं सविलासः सानुषुक्षितिभृतो व्रजदेव्यः हर्षयन्यर्हि वेणुरवेना जातहर्ष उपरम्भति विश्वं महदतिक्रमणशङ्कितचेता मन्दमन्दमनुगर्जति मेघः सुहृदमभ्यवर्षत्सु मनोभिः छायया च विदधत्कृतपत्रम् विविधगोपचरणेषु विदग्धो वेणुवाद्य उरुधा निजशिक्षाः तव सुतः सति यदाधरबिम्बे दत्तवेणुरनयत्स्वरजातीः सवनशस्तदुपधार्य सुरेशाः शक्रशर्वपरमेष्ठिपुरोगाः कवय आनतकन्धरचित्ताः कश्मलं ययुरनिश्चिततत्त्वाः निजपदाब्जजलैर्ध्वजवज्र नीरजाङ्कुशविचित्रललामैः व्रजभुवः शमयन्कुरतोदं वर्ष्मधुर्यगतिरीडितवेणुः व्रजति तेन वरं सविलासा वीक्षणार्पितमनो भववेगाः कुजगतिं गमिता न विदामः कश्मलेन कबरं वसनं वा मणिधरः क्वचिदा गणयन् गामालयादयितगन्धतुलस्याः प्रणयिनोऽनुचरस्य कदांसे प्रक्षिपन् भुजमगायत यत्र क्वणितवेणुरववञ्चितचित्ताः कृष्णमन्वसत कृष्णगृहिण्यः गुणगणार्णमनुगत्य हरिण्यो गोपिका इव विमुक्तगृहाशाः कुन्दधामकृतकौतुकवेषो गोपगोधनवृतो यमुनायां नन्दसूनुरनघे तव वत्सो नर्मदः प्रणयिनां विजहार मन्दवायुरुपवात्यनुकूलं मानयन्मलयजस्पर्शेन वन्दिनस्तमुपदेवगणाये वाद्यगीतबलिभिः परिबभ्रुः वत्सलो व्रजगवां यदगध्रो वन्द्यमानचरणः पथिवृद्धैः कृत्स्नगोधनमुपोह्य दिनान्ते गीतवेणुरनुगेटितकीर्तिः उत्सवं श्रमरुचापि मुनीनां
उत्सवं श्रमरुचापि दृशीनामुन्नयन् खुररजश्छुरितस्रक दित्सदैति सुहृदाशिष एष देवकी जठरभूरुडुराजः मदविघोर्नितलोचन ईषन्मानदस्व सुहृदाम्बनमाली बदरपाण्डुवदनो मृदुगण्डं मण्डयन् कनककुण्डललक्ष्म्या यदुपतिर्द्विरदराजविहारो यामिनीपतिरिवैषदिनान्ते मुदितवक्त्र उपगायति मुदितवक्त्र उपयाति दुरिन्तम् मुदितवक्त्र उपयाति दुरन्तम् मोचयन् व्रजगवान्दिनतापम्। श्रीशुक उवाच एवं व्रजस्त्रियो राजन् गृष्टलीलानुगायतीः रेमिरेहस्तु तच्चित्तास्तन्मनस्का महोदयाः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वृन्दावन क्रीडायां गोपिकायुगलगीतन्नाम पञ्चत्रिंशोत्सवः। श्रीकृष्णार्पणमस्तु। श्री वृंदावन बिहारी लाल की जय।